जेमा च मे महिमा च मे वरिमा च मे प्रथमा च मे भ्रस्मा च मे द्राथुया च मे वृद्धं च मे वृद्धश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सञ्च मे मजश्च मे। ॐ शान्तिः शान्तिः शान्तिः। सञ्च मे मजश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे अर्धं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे मित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे। ॐ वसोर्धारां जुहाति वसोर्मेधारा सददिवा एषा हूयते घृतस्य वाहेन मेषाधारामस्मिन् लोके तेजो वाच्यं तेजो वसोर्धारा तेजसैवास्मै तेजो वरुन्धे च कामा वै वसोर्धारा कामानेवावरुन्धे। यं कामयेत प्राणानस्यान्नाच्यम् सर्वं वै पूर्णाहुतिः। अथ इयं वै पूर्णाहुतिः। माता महाराज्ञी की, మాతా మహారాజ్ఞి की। యా, ఈ సుగంధ ద్రవ్యాలన్నీ తీసుకోండి. ఆ పళ్ళెం మొత్తం కూడా తలుచుకోండి. మాతా మహారాజ్ఞి की, చండీ పరాదేవతకు జయ జయ హే భక్తవత్సలే పరమ పావని కళ్యాణ హేతవే। माता पाहि जगन्माता पाहि। हर दुर्गे हर दुर्गे हर दुर्गे हर हर नमः पार्वतीपतये हर हर महादेव हर हर महादेव। लक्ष्मीरमण वरद गोविंद।